ॐ श्री गणेशाय नमः। श्री ऋणमोचन महागणपति स्तोत्रम् विनियोगः। अस्य श्री ऋणमोचन महागणपति स्तोत्रस्य शुक्राचार्य ऋषिः अनुष्टुप् छन्दः। श्री ऋणमोचक महागणपति देवता मम ऋणमोचन महागणपति प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम् रक्तांगं रक्तवस्त्रं सितिकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनम् दोर्भिः पाशाङ्कुशेष्टाभ्यधरं तुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षड्क्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तमेकं ब्रह्मा सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। बालनेत्रं बालचन्द्रं पाशाङ्कुशधरं विभुं चामराङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेत् नरः खड्मांसाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षड्क्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तमेकं ब्रह्मा सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। बालनेत्रं बालचन्द्रं पाशाङ्कुशधरं विभुं चामराङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेत् नरः खड्मांसाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षड्क्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तमेकं ब्रह्मा सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये।
कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये बालनेत्रं बालचन्द्रं पाशाङ्कुशधरं विभुं चामराङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठे नरः खड्मांसाभ्यन्तरेणैव ऋणमुक्तो भविष्यति स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षड्क्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तमेकं ब्रह्मा सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये बालनेत्रं बालचन्द्रं पाशाङ्कुशधरं विभुं चामराङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठे नरः खड्मांसाभ्यन्तरेणैव ऋणमुक्तो भविष्यति स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षड्क्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तमेकं ब्रह्मा सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये बालनेत्रं बालचन्द्रं पाशाङ्कुशधरं विभुं चामराङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठे नरः खड्मांसाभ्यन्तरेणैव ऋणमुक्तो भविष्यति स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षड्क्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तमेकं ब्रह्मा सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं
कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनम् ॐ धूमप्रियं देवं नमामि ऋणमुक्तये बालनेत्रं बालचन्द्रं पाशाङ्कुशधरं विभुं चामराङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठे नरः खड्मांसाभ्यन्तरेणैव ऋणमुक्तो भविष्यति स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षड्क्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तमेकं ब्रह्मा सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनम् ॐ धूमप्रियं देवं नमामि ऋणमुक्तये बालनेत्रं बालचन्द्रं पाशाङ्कुशधरं विभुं चामराङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठे नरः खड्मांसाभ्यन्तरेणैव ऋणमुक्तो भविष्यति स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षड्क्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तमेकं ब्रह्मा सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनम् ॐ धूमप्रियं देवं नमामि ऋणमुक्तये बालनेत्रं बालचन्द्रं पाशाङ्कुशधरं विभुं चामराङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठे नरः खड्मांसाभ्यन्तरेणैव ऋणमुक्तो भविष्यति स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षड्क्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तमेकं ब्रह्मा सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये
रक्तांबरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीतांबरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्रांबरं धूम्रवर्णं धूम्रगन्धानुलेपनम् ॐ धूमप्रियं देवं नमामि ऋणमुक्तये बालनेत्रं बालचन्द्रं पाशाङ्कुशधरं विभुं चामराङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेत् नरः खड्मांसाभ्यन्तरेणैव ऋणमुक्तो भविष्यति।